श्रीमद्भागवत महात्म्यै अथ द्वितीयोऽध्यायः। नारदो उवाच वृथाखेद्यसे बाले अहो चिन्तां तुरा कथं श्रीकृष्णचरणाम्भोजं स्मरदुःखं गमिष्यति। द्रौपदी च परित्राता येन कौरवकशमलात् पालिता गोपसुन्दर्यः सह कृष्णः क्वापि नो गतः। त्वां तु भक्तिप्रिया तस्य सत्तं प्राणोऽधिका त्वयाहुतस्तु भगवान् याति नीचग्रहेष्वपि। सत्यादित्रियुगे बौद्धवैराग्यं मुक्तिसाधकौ कलौ तु केवला भक्तिः ब्रह्मसायुज्यकारिणी। नित्यश्चित्य चिद्रूपः सद्रूपां त्वां ससर्जः परमानन्दचिन्मूर्तिः सुन्दरीं कृष्णवल्लभां। बदवाञ्जलिं त्वया पृष्टं किं करोमीति चेकदा त्वां तदाज्ञया पायत कृष्णो मद्भक्तान् पोषयति च। अङ्गीकृतं त्वया तद्वै प्रसन्नोऽभूद्धिस्तदा मुक्तिं दासीं ददौ तुभ्यं ज्ञानवैराग्यकाविमौ। पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च भूमौ भक्तविपोषाय छायारूपं त्वया कृतं। मुक्तिं ज्ञानं विरक्तिं च सह कृत्वा गता भुवि कृतादिद्वापरश्रियान्तं महानन्देन संस्थिता। कलौ मुक्तिक्षयं प्राप्तः पाखण्डा मयि पीडिता त्वदाज्ञया गता शीघ्रं वैकुण्ठं पुनरेव सा। स्मृता त्वयापि चात्रैव मुक्तिरायाति याति च पुत्रीकृत्या त्वयैमौ च पार्श्वे स्वस्यैव रक्षितौ। उपेक्षातः कलौ मन्दो वृद्धजातो सुतो तव तथापि चिन्तां मुच्य त्वमुपायं चिन्तयाम्यहम्। कलिना सादृशः कोऽपि युगो नास्ति वरानने तस्मिंस्त्वां स्थापयिष्यामि गेहे गेहे जने जने। अन्यास्तिरस्कृत्य पुरस्कृत्य महोत्सवान् तदा नाहं हरेर्दासो लोके त्वां न प्रवर्तये। त्वदन्विताश्च ये जीवा भविष्यन्ति कलाविह पापिनो अपि गमिष्यन्ति निर्भयं कृष्णमन्दिरं। येषां चित्ते वसेत् भक्तिः सर्वदा प्रेमरूपिणी न ते पश्यन्ति कीनाशं स्वप्ने अपयमलमूर्तयः। न प्रेतो न पिशाचो वा राक्षसो वा वा भक्तियुक्तमनस्कानां स्पर्शने न प्रभुर्भवेत्। न तपोभिर्न वेदैश्च न ज्ञानेनपि कर्मणा हरिर्हि साध्यते भक्त्या प्रमाणं तत्र गोपिका। नृणां जन्मसहस्रेण भक्तो प्रीतिर्हि जायते कलौ भक्तिर्भक्त्या कृष्णः पुरः स्थितः। भक्तिद्रोहकरा ये चाते सदनन्ति जगत्त्रये दुर्वासा दुःखमापन्ना पुरा भक्तविनिन्दिका। अलं व्रतेरलं तीर्थेरलं योगेरलं मखे अलं ज्ञानकथा लापेर्भक्तिरेकेव मुक्तिदा। श्रुतोवाच इति नारदनिर्णीतं स्वमाहात्म्यं निशम्य सा सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यं ब्रवीत्। भक्तिरुवाच अहो नारद धन्योऽसि प्रीतिस्ते मयि निश्चला। कदाचिद् विमुच्यामि चित्ते स्थास्यामि सर्वदा। कृपालुना त्वया साध्यो मदबाधाध्वंसिताक्षणात् पुत्रयोस्य चेतना नास्ति ततो बोधय बोधय। श्रुतोवाच तस्यावचा समाकर्णकारुण्यं नारदो गता तयोर्बोधनमारेभे कर्णाग्रेण विमर्दयन्। मुखं संयोज्य कर्णान्ते शब्दमुच्चै समुच्चरान्। ज्ञानं प्रबुध्यतां शीघ्रं रेवैरुध्यतां वेदान्तघोषैश्च गीतापाठैर्मुहुर्मुहुः बोधयामानो तदा तेन कथञ्चिच्छोत्थितो बलात्। नेत्रैर्नवलोकान्तो जम्भन्तो शालसावभौ
बकवत पलितौ प्रायः शुष्ककाष्ठसमाङ्गकौ च्युतछामौ तौ निरीक्षे वः पुनः स्वापपरायणो ऋषिचिन्तापरो जाता किं विधेयम् इति च अहो निद्रा कथं याति वृद्धत्वं च महत्तरं चिन्तयानीति गोविन्दं स्मारयामास भार्गवा एवं वाणी तदेवा भून्नमा ऋषिखिद्यतामिति युध्यमः सफलस्ते अयं भविष्यति न संशयः एतदर्थं तु सत्कर्म सुरर्षे त्वं समाचर ततत्ते कर्माभिधाशयन्ति साधवा साधुभूषणः सत्कर्मणि कृते तस्मिन् सन्निद्रा वृद्धतानयो गमिष्यति क्षणात् भक्तिः सर्वतः प्रसरिष्यति इत्याकाशवचः स्पष्टं तत्सर्वैरपि विश्रुतं नारदो विस्मयं लेभे नेदं ज्ञामीति ब्रुवन् नारदोवाच अन्यापि गुप्त्वेन निरूपितं किं वा तत्साधनं कार्यं येन कार्यं भवेत्तयो क्वा भविष्यन्ति सन्तस्ते कथं दाशयन्ति साधनं मयात्र किं प्रकर्तव्यं यदुक्तं व्योम भाषय श्रुत उवाच तत्र द्वापि संस्थाप्य नरगतो नारदो मुनि तीर्थं तीर्थं विनिष्क्रम्य प्रश्नमार्गे मुनीश्वरान् वृत्तान्ता श्रूयते सर्वे किञ्चिन्निश्चित्य नोच्यते असाध्यं केचन प्रोचुर्दुर्ज्ञेयामिति चापरे मूकीभूतास्तथान्ये तु कियन्तस्तु पलायिताः हाहाकारो महानासीत् त्रैलोक्ये विस्मयावहः वेदान्तघोषैश्च गीतापाठैर्विबोधितं भक्तिज्ञानविरागाणां नोदतिष्ठत्रिकं यदा उपायो नापरोऽस्तीति कर्णे कर्णे जपाञ्जनः योगिना नारदेनापि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तुमिति रैरिहिमानुषे एवं ऋषिगणे पृष्टेर्निर्णयोक्तं दुराशदं तश्चिन्तातुरा सोऽथ बद्रीवनमागत तपश्चरामि चात्रेति तदर्थं कृतिनिश्चयः दर्श पुरतः सनकादि मुनीश्वरान् कोटिसूर्यसमाभासानुवाच मुनिसत्तमः नारदोवाच इदानीं भूरिभाग्येन भवद्भिः सङ्गमो अभवत् कुमार ब्रुवतां शीघ्रं कृपां कृत्वा ममोपरि भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुताः पञ्चहायनसंयुक्ताः पूर्वेषामपि पूर्वजाः सदा वैकुण्ठनिलया हरिकीर्तनतत्परा लीलामृतरसोन्मतः कथामात्रिकजीवनः हरिशरणमेवं हि नित्यं येषां मुखे वचः यतः कालसमादिष्टा जरायुष्मान् न बाधते येषां भ्रूभृङ्गमात्रेण द्वारपालो हरेः पुरा भूमौ निपतितौ सदयो यत्कृपातः पुरं गतो अहो भाग्यस्य योगेन दर्शनं भवतामिह अनुग्रहस्तु कर्तव्यो मयि दीने दयापरे अशरीरगिरोक्तं यतत किं साधुमुच्यताम् अनुष्ठेयं कथं तावत् प्रब्रुवन्तु सविस्तरं भक्तिज्ञानविरागाणां सुखमुत्पद्यते कथं स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः कुमारा ऊचो चिन्तां कुरु देवर्षे हर्षं चित्ते समावह उपायः सुखसाधयो अत्र वर्तते पूर्व एव हि अहो नारदधन्यो असि विरक्तानां शिरोमणिः सदा श्रीकृष्णदासानामग्रणीर्योगभास्करः
त्वयि चित्रं न मन्तव्यं भक्त्यर्थम् अनुवर्तिनी घटते कृष्णदासस्य यः भक्तिः संस्थापनात् सदा ऋषिर्भिर्बहवो लोके पन्थानः प्रकटीकृताः श्रमसाध्यश्च ते सर्वे प्रायः स्वर्गफलप्रदाः वैकुण्ठसाधकः पन्था सा तु गोप्यो हि वर्तते तस्योपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते सत्कर्म तव निर्दिष्टं व्योमवाचा तु यत् पुरा तद्युच्यते शृणुष्वाद्य स्थिरस्य चित्तः प्रसन्नधने द्रव्ययज्ञस्तपो यज्ञा योगयज्ञस्तथा परे स्वाध्याय ज्ञानयज्ञश्च ते तु कर्मविसूचकः सत्कर्मसूचको नूनं ज्ञानयज्ञः स्मृतो बुधे श्रीमद्भागवतालापः सा तु गीता शुकादिभिः भक्तिज्ञानविरागाणां तद्घोषेण बलं महत् व्रजिष्यतीन्द्वयोः कष्टं सुखं भक्तेर्भविष्यति प्रलयं हि गमिष्यन्ति श्रीमद्भागवतध्वने कलेरदोषायिमी सर्वे सिंहशब्दाद् इव ज्ञानवैराग्यसंयुक्ता भक्तिः प्रेमरसावह प्रतिगेहं प्रतिजनं तथा किरणां करिष्यति। नारदोवाच वेदघोषे च गीतापाठे प्रबोधितं भक्तिज्ञानविरागाणां नोदतिष्ठत्रिकं यदा श्रीमद्भागवतालापात् तत्कथं बोध्यमेष्यति तत्कथाशु तु वेदार्थः श्लोके श्लोके पदे पदे चिदनन्तु संशयं ह्येनं भवन्तो अमोघदर्शनाः विलम्बो नात्र कर्तव्यः शरणागतवत्सला कुमारोचु वेदोपनिषदां सा राजजाता भागवती कथा अत्युत्तमा ततो भाति पदगभूता फलाकृति आमूलाग्रं रसस्तिष्ठन्नास्तेन स्वाद्यते यथा दुग्धितं सर्पैर्स्वादयोपकल्पते पृथग्भूतां हि तद्गव्यं देवानां रसवर्धनं इक्षूणामपि मदीयान्तं शर्करा व्याप्तिष्ठति पृथग्भूता च सा तथा भागवती कथा इदं भागवतं नाम पुराणं समन्वितं भक्तिज्ञानविरागाणां स्थापनाय प्रकाशितं वेदान्तवेदषु शनाते गीतायाः पिकर्तरि परितापवती व्यासे मुह्यत्य ज्ञानसागरे तदा त्वया पुरा प्रोक्तं चतुश्लोकसमन्वितं तदीयश्रवणात् साधयो निर्बाधो बादरायणः तत्र मे विस्मयः केन यतः प्रश्न करो भवान् श्रीमद्भागवतं श्रावयं शोकदुःखविनाशनम्। नारदोवाच दर्शनं च विनिहन्त्य शुभानि साधयः श्रेयस्तनोति भवदुःखदवार्धितानम् निःशेषशेषमुखगीतकथैकपानः प्रेम प्रकाशकृतये शरणं गतोऽस्मि भाग्योदयेन बहुजन्म सम